वन्दे गुरुपरम्परा। श्री गुरुभ्यो नमः। न्यायशास्त्रे व्याप्तिलक्षणस्य प्राधान्यं खलु सर्वजनविदितं तदेव वयं पठिष्यामः। मणिकारस्य गङ्गेशोपाध्यायस्य यत् व्याप्तिसिद्धान्तलक्षणं तद् एतत्। अत्रोच्यते प्रतियोग्यसमानाधिकरण यत् समानाधिकरण अत्यन्ताभाव प्रतियोगितावच्छेदकावच्छिन्नं यन्न भवति तेन समं तस्य सामानाधिकरण्यं व्याप्तिः। गङ्गेशीय सिद्धान्तलक्षणं सम्यक् पठिष्यामः, पूर्णतया पठिष्यामः। दीधितिकारस्य यः सिद्धान्तलक्षणग्रन्थः तमपि पठिष्यामः पूर्णतया। परन्तु सिद्धान्तलक्षणजागदीश्याः पठनं पूर्णतया भविष्यति वा न वा इति तु न इदानीं निर्णीयम्। एतस्य निर्णयः यथाकालम् एव स्यात् इति मन्ये। ग्रन्थः तु सुदीर्घः। समयः अस्ति चेत् पूर्णस्य ग्रन्थस्य पठनं भवेत्, अन्यथा न तु पूर्णतया पठनम्। भाषाद्वयद्वारेण अस्माकम् आलोचनं भविष्यति। देवभाषायां भविष्यति, आङ्ग्लभाषायामपि भविष्यति। I welcome all of you. This course is going to be a bilingual course. It will be partly in Sanskrit and partly in English. So the main topic for us is pervasion, which is a translation of Vyapti. Roughly the idea is this. I would like to start from the very scratch. So what's the idea? Y pervades X if and only if every case of X is a case of Y. This is a schematic representation of pervasion. Now it's very clear that this is the heart of an inference or an inferential cognition. Once again, an inference can be presented schematically. Here it is. S has T since S has R. Here, S stands for the inferential site, T for the target. Target means the thing that is being inferred, and R, the reason from which the target is being inferred. And the site of the inference means where the entire inference takes place. A concrete example of an inference is this. This hill has fire since it has smoke. Here the hill is the site and the target is fire and the reason is smoke. And then what is the pervasion that underlies the entire inference, which is the very heart, the life of the inference? It is every case of having smoke is a case of having fire. So here, X has been replaced by smoke and Y by fire. We will study the conclusive definition of pervasion by Gangesha. Also, we will study Siddhanta Lakshana Didhiti, which is a commentary on
this part written by Gangesha, and Siddhanta Lakshana Didhiti is written by Raghunatha Shiromani. And then we will try to read Siddhanta Lakshana Jagadishi, which is a commentary on Didhiti by Jagadisha. If we have time to do it, then we will read the entire text. If not, we will read parts of it. With that, I now switch to Sanskrit. We'll start with the technical terms. Prathamam tu पारिभाषिक पदानि. भवान् सर्वाणि पारिभाषिक पदानि जानाति इति न संशयः, तथापि एतेषाम् आलोचनं ग्रन्थस्य सुखबोधार्थम्. पारिभाषिक पदेषु इदानीं प्रथमम् अवच्छेदक इति पदम्. अवच्छेदकः धर्मः अपि भवितुं शक्नोति, सम्बन्धः अपि भवितुं शक्नोति. उदाहरणम् अत्र. प्रथमं तु कः अवच्छेदकः इति विचारः. यं धर्मं पुरस्कृत्य कश्चित् पदार्थः कारणं कार्यं वा साध्यो वा भवति, स एव धर्मः कारणत्वस्य कार्यत्वस्य वा साध्यत्वस्य वा अवच्छेदकधर्मः. यथा इदानीं दृष्टान्तः दण्डं घटकारणम् इति प्रसिद्धम्. अत्र दण्डं दण्डत्वधर्मपुरस्कारेण एव कारणं भवति. पुनः घटत्वधर्मं पुरस्कृत्य घटः अत्र कार्यं भवति इति दण्डत्वं कारणतावच्छेदकं, घटत्वं कार्यतावच्छेदकं. परन्तु अवच्छेदकग्रहणस्य प्रयोजनं किम्? उत्तरम् एतत्. दण्डे बहवः धर्माः सन्ति, यथा दण्डत्वं, द्रव्यत्वं वा पदार्थत्वं वा. तस्मात् दण्डं, द्रव्यं च पदार्थश्च. अवश्यं दण्डं परन्तु दण्डम् अत्र द्रव्यरूपेण घटकारणं न भवति. यस्मात् यत्किमपि द्रव्यं न घटकारणम्. अत्र दण्डं दण्डरूपेण एव घटकारणम्. यदि अत्र द्रव्यत्वं पुरस्कृत्य दण्डं कारणं स्यात्, तदा यत्किमपि द्रव्यं तद् भवेत्, परन्तु दण्डेन एव अस्माकं कार्यसिद्धिः, न येन केनापि द्रव्येण. कार्यसिद्धिः इति घटनिर्माणम्. अतः दण्डत्वमेव कारणतावच्छेदकम्. तद्वत् यः कोऽपि पदार्थः अत्र कार्यं न भवति, घट एव भवति. तस्मात् घटत्वम् एव कार्यतावच्छेदकम्. दण्डं घटकारणम् इति ज्ञाने दण्डं केवलं दण्डरूपेण भासते, घटः केवलं घटरूपेण भासते. तस्मात् ज्ञाने यः धर्मः भासते स एव अवच्छेदकधर्मः भवति. तदा अत्र कारणतावच्छेदकधर्मः दण्डत्वं, कार्यतावच्छेदकधर्मः घटत्वम्. चित्रे एतदेव प्रदर्शितम्. कारणं दण्डम् इति अस्माभिः पूर्वमुक्तं. तस्मात् कारणत्वं कारणता वा दण्डे. पुनः दण्डे दण्डत्वं दण्डरूपेण यस्मात् दण्डं कारणं, तस्मात् कारणत्वं दण्डत्वावच्छिन्नम्. तद्वत् कार्यत्वं
घटत्वेन अवच्छिन्नम्, कार्यतावच्छेदकं घटत्वम् इत्यपि भवितुं शक्नोति। इदानीं निरूप्य निरूपक भावस्य विचारः। साकांक्षधर्मौ परस्पर निरूपकौ परस्पर निरूप्यौ च भवतः। यथा कार्यता कारणते, साकांक्षधर्मः इति कार्यतां विना कारणता न भवितुं शक्नोति। कारणम् अस्ति चेत् कार्यम् अवश्यमस्ति, तद्वत् कार्यम् अस्ति चेत् कारणम् अवश्यमस्ति। तद्वत् आधारः नास्ति चेत् आधेयः न भवितुं शक्नोति, आधेयः नास्ति चेत् आधारः न भवितुं शक्नोति इति आधेयता आधारतेऽपि साकांक्षधर्मौ, तद्वत् अभावप्रतियोगिते अपि, तद्वत् स्वत्वस्वामित्वे अपि। एवं साकांक्षधर्मयोः मध्ये यः सम्बन्धः स एव निरूप्य निरूपक भावः। एकधर्मेण अत्र अपरस्य निरूपणं भवति। अस्मिन् स्थले दण्डं घटकारणम् इति स्थले कारणत्वं तु कार्यता निरूपितं, कार्यत्वं तु कारणता निरूपितं। तदा कथं निर्वचनं भवितुं शक्नोति? अत्र या कार्यता तस्याः निर्वचनं विवरणं कथं भवितुं शक्नोति? पारिभाषिकनिर्वचनं तस्याः कार्यतायाः एवं भवति। दण्डत्वावच्छिन्न कारणता निरूपित घटत्वावच्छिन्न कार्यता, सा तु घटे एव भवति। पुनः घटत्वावच्छिन्न कार्यता निरूपित दण्डत्वावच्छिन्न कारणता, सा दण्डे एव भवति। यथा धर्मः अवच्छेदकः तथा सम्बन्धः अपि अवच्छेदकः भवितुं शक्नोति। अत्र अस्माकं ज्ञानं घटवत् भूतलम् इति। घटः भूतले वा यदस्ति तत् किञ्चित् धर्मपुरस्कारेण केनचित् सम्बन्धेन तद् आधारे भवति इति नियमः तु प्रसिद्धः। अत्र घटः आधेयः, आधारः भूतलम्। घटः आधेयः इति घटनिष्ठवृत्तित्वम्, अत्र न वृत्तत्वं परन्तु वृत्तित्वं। घटनिष्ठवृत्तित्वम् इति आधेयत्वं घटत्वावच्छिन्नं। कथम्? अत्र घटः एव भवति भूतले, न तु अन्यपदार्थः। यद्यपि घटः अपि पदार्थः, परन्तु घटः अत्र घटरूपेण एव आधेयः। तदा अत्र घटत्वावच्छिन्न वृत्तित्वं। पुनः घटः भूतले संयोगसम्बन्धेन वर्तते। तस्मात् घटनिष्ठवृत्तित्वं संयोगसम्बन्धावच्छिन्नं च, एवं वृत्तित्वं धर्मसम्बन्धावच्छिन्नं, न केवलं धर्मावच्छिन्नम्। एतावत्पर्यन्तं किं पठितम् अस्माभिः? प्रायशः ज्ञाने अवच्छेदकसम्बन्धोऽपि भासते, न केवलं धर्मः। अनुमितिस्थले कथम् अवच्छेदकधर्मसम्बन्धौ भवतः इति विचारः इदानीं। यत्र पर्वतरूपपक्षे धूमः हेतुः,
तत्र यथा धूमे धूमत्वा द्रव्यत्वा पदार्थत्वादयः बहवः धर्माः भवन्ति, तथा पर्वतेन सह संयोगकालिकादयः बहवः सम्बन्धाश्च भवन्ति। कथं कालिकसम्बन्धः? कालः सर्वाधारः इति नैयायिकानां सिद्धान्तः। अत्र जन्यपदार्थः अपि कालपदवाच्यः। तदा कालिकसम्बन्धेन सर्ववस्तु महाकालजन्यपदार्थेषु भवति, काले भवति, यस्मात् जन्यपदार्थः अपि कालपदवाच्यः। तस्मात् सर्ववस्तु कालिकसम्बन्धेन महाकालजन्यपदार्थेषु भवति। पर्वतोऽपि जन्यपदार्थः, ततः कालिकेन धूमः पर्वतेऽपि भवति। दैशिकसम्बन्धेनापि धूमः पर्वते भवति, परन्तु अस्मिन् स्थले न कालिकस्य ग्रहणम्। कथं? यस्मात् अस्माकं ज्ञानं पर्वतः वह्निमान् धूमात् इति। अत्र हेतुः संयोगसम्बन्धेन एव पर्वते भवति। ज्ञाने संयोगसम्बन्धः एव भासते, न तु कालिकादयः भासन्ते। धूमत्वावच्छिन्न धूमः, तस्मात् कालिकेन न ज्ञाने इति अस्माकं सिद्धान्तः। धूमः संयोगेन वर्तते इति ज्ञानात्। अनन्तरम् अत्र अवच्छेदकस्य पठनम् अत्र तु अति सरलम् अस्माकं पठनं, परन्तु अवच्छेदकत्वनिरुक्तौ अवच्छेदकस्य सम्यक् लक्षणम् अस्ति दीदितिकारस्य अवच्छेदकत्वनिरुक्तौ। इदानीं तु एतस्य अवच्छेदक इति पदस्य सरलव्याख्यानम्। अनन्तरम् अभावः। घटो भूतले न पर्वते। चित्रे तत् प्रदर्शितम्। तदा पर्वते घटाभावः अस्ति, यस्मात् पर्वते घटो नास्ति। अस्य अभावस्य प्रतियोगी घटः, तस्मात् अभाव प्रतियोगिता घटे अस्ति। अत्र घटत्वधर्मं पुरस्कृत्य एव घटः प्रतियोगी भवति। पर्वते कः नास्ति? पर्वते घटः नास्ति इति ज्ञानम् अत्र। तस्मात् घटत्वं भवति प्रतियोगिता अवच्छेदकम्। पुनः घटः नास्ति पर्वते इति ज्ञानम् अत्र संयोगसम्बन्धः अपि भासते। कथं? घटः संयोगेन पर्वते नास्ति इति ज्ञानम्। इति ज्ञानात् एतत्तु स्पष्टम्। तस्मात् संयोगः अत्र प्रतियोगितायाः अवच्छेदकसम्बन्धः। तस्मात् एतत् वक्तुं शक्नोमि। घटनिष्ठा प्रतियोगिता अत्र स्मर्तव्यं। प्रतियोगिता तु घटे एव, न तु पर्वते। अभावः पर्वते, परन्तु प्रतियोगिता प्रतियोगिनी। घटनिष्ठा या प्रतियोगिता सा घटत्वावच्छिन्ना, संयोग संबंधावच्छिन्ना च। अनन्तरम् आङ्ग्लभाषायाम् एतेषां पारिभाषिकपदानां पठनं भविष्यति कालान्तरे द्वितीये पाठे। नमस्कारः।